ओम नमो भगवते वासुदेवाय। जय श्री कृष्ण। दोस्तों, मित्रों, माताओं, बहनों, श्री हरि भगवान विष्णु के 1000 नामों की महिमा अवर्णनीय है। इन नामों का संस्कृत रूप विष्णु सहस्र नाम के प्रतिरूप में विद्यमान है। विष्णु सहस्र नाम का पाठ करने वाले अथवा श्रवण करने वाले व्यक्ति को यश, सुख, ऐश्वर्य, संपन्नता, सफलता, आरोग्य एवं सौभाग्य की प्राप्ति होती है तथा सभी मनोकामनाओं की पूर्ति होती है। तो आइए सुनते हैं श्री विष्णु सहस्र नाम का पाठ। आपसे निवेदन है, कृपया इस पाठ को पूरा जरूर सुने। भगवान विष्णु आप पर अपनी कृपा जरूर बनाएंगे। दोस्तों, मित्रों, चैनल पर नए हैं तो सब्सक्राइब भी जरूर करें, वीडियो को लाइक करें, कमेंट बॉक्स में जय श्री हरि जरूर लिखें। ओम नमो भगवते वासुदेवाय नमः। ओम विश्वम विष्णु फसटकारो भूत भव्य भवत प्रभु भूत कृत भूत भृत भावो भूतात्मा भूत भावना भूतात्मा परमात्मा चामुक्तानां परम गति अव्ययः पुरुष साक्षी क्षेत्रज्ञो अक्षरेव च योगो योग विदाम नेता प्रधान पुरुषेश्वरा नारसिंह वपुः श्रीमान केशवा पुरुषोत्तमा सर्वः शिवा स्थाणुः भूताधिनिधि अव्ययः संभवो भावनो भर्ता प्रभवा प्रभुः ईश्वरा स्वयंभुः शंभुः आदित्यः पुष्कराक्षो महाश्वनः आनादिनिधनो दाता विधाता धातुरुक्तमः अप्रमेयो ऋषिकेशः पद्मनाभो अमर प्रभुः विश्वकर्मा मनुस्तुष्टा स्त्विष्ठः स्त्विरो ध्रुवः आग्रायः शाश्वतः कृष्णो लोहिताक्षः प्रतर्दनः प्रभूतः त्रिककुबधाम पवित्रममङ्गलं परम् ईशानः प्राणदा प्राणो ज्येष्ठः श्रेष्ठः प्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमी धन्वी मेधावी विक्रमः क्रमः अनुतमो दुराधर्षा कृतज्ञः कृतियात्मवान् सुरेशा शरणं शरम शिवेश्वरेतः प्रजाभवः अहः संवत्सरो व्याला प्रत्यया सर्वदर्शनः अजा सर्वेश्वरः सिद्धा सिद्धिः सर्वाधिअच्युता वृषा कपिः अमेयात्मा सर्वयोगविनिःसृतः वसुः यवसुमनः सत्या सामात्मा समितः समा अमोघः पुण्डरीकाक्षो वृषकर्मः वृषाकृतिः रुद्रो बहुशिरः प्रभु विश्वयोनिः शुचिस्रवाः अमृतः शाश्वता स्थाणुः वारारोहो महातपा सर्वगः सर्वविद्यमानुः विविक्सेनो न जनार्दनः
वेदो वेदविदयं व्यगो वेदांगो वेदवित् कविः लोकाध्यक्षः सुराध्यक्षो धर्मध्यक्षः कृताकृतः चतुरात्मा चतुर्विभुः चतुर्द्रष्टः चतुर्भुजः भ्राजिष्णुः भोजनं भोक्ता सहसिणुः जगदादिजः अनगोः विजयो जेता विश्वयोनिः पुनर्वसुः उपेन्द्रो वामनः प्रांशु अमोघः शुचिर्जिता यतीन्द्र संग्रह सर्गो घृतात्मा नियमो यमः वेदो वैदः सदा योगी वीरहा माधवो मधुः अति इंद्रियो महामायो महोत्साहो महाबला महाबुद्धि महावीर्यो महाशक्ति महाधुति अनिर्देश्य वपुः श्रीमान् अमेयात्मा महादृढक महेश्वासो महीभर्ता श्रीनिवासः सतां गतिः अनिरुद्धः सुरानन्दो गोविन्दो गोविन्दापतिः मारीचिदमनो हंसः सुपर्णो भुजगोत्तमः हिरण्यनाभः सुतपः पद्मनाभः प्रजापतिः अमृत्युः सर्वदकसिंहः सन्धाता सन्धिमान् स्थिरः अजो दुर्मशरणः शास्तः विश्रुतात्मा सुरारिः गुरु गुरुतमो धाम सत्यः सत्य पराक्रमा निमसो अहनिमेषः स्त्रीवी वाचस्पतिः उदारधिः अग्रणिः ग्रामणिः श्रीमान् न्यायो नेता समीरणः सहस्रमूर्धा विश्वात्मा सहस्राक्षः सहस्रपात् आवर्तनो निवृत्तात्मा संवृत्तः संप्रवर्धनः अहः संवर्तको वहि अनिलो धरणीधरः सुप्रसादः प्रसन्नात्मा विश्वधक विश्वभुक विभः सत्कर्ता संस्कृतः साधुः जुह्नुः नारायणो नरः असंख्येयो अप्रमेयात्मा विशिष्टः सिद्धकृतशुचिः सिद्धार्थः सिद्धिसंकल्पः सिद्धिता सिद्धिसाधना वृषाही वृषभो विष्णुः वृषपर्वः वृषोदरः वर्धनो वर्धनमानश्च विविक्तः श्रुतिसागरः सुभुजो दुर्धरो वाग्मी महेन्द्रो वसुदो वसुः नेकरूपो बृहद्रूपा शिपिशिष्ठः प्रकाशिनः तेजः तेजोः धुतिधरः प्रकाशात्मा प्रतापना हृद्याय स्पष्टाक्षरो मन्त्रः चन्द्रांशुः भास्करः द्युतिः अमृतांशु द्रवो भानु शशिबिन्दुः सुरेश्वरः औषधं जगतः सेतु सत्यधर्म पराक्रमः भूतभव्य भवतनाथः पवना पावनो अनलः कामः कामकृतकान्तः कामः कामप्रदः प्रभुः युगादिकृतयुगावर्तो नैकमायो महासन
अदृश्यो व्यक्तरूपश्च सहस्रजित अनन्तजित् इष्टो विशिष्टः शिष्टेष्ठः शिखण्डी नहुषो व्रसः क्रोधः क्रोधग्रतकर्ता विश्वबाहु महीधरः अच्युत प्रार्थितः प्राणा प्राणिदो वासुवानिजा अपांग निधिर्धिताष्ठिनम अप्रमत प्रतिष्ठित स्कंदधरो धुर्यो वरदो वायुवाहन वासुदेव बृहद्भानु आदिदेवः पुरुन्दरः अशोकातारणातारः शूरः शौरिजनेश्वरः अनुकूलः शतावर्तः पद्मी पद्मनिभेक्षणः पद्मनाभो अरविन्दाक्षः पद्मगर्भः शरीवृभृता महिर्धीरध्यो वृद्धात्मा महाच्छो गरुडध्वजा अतुलः सचयो भीमां समयोग्यो हरिवर्षिः नाभो अरविन्दाक्षः पद्मगर्भः शरीवृत् महर्धीरद्धो वृद्धात्मा महाच्छो गरुडध्वजः अतुलः सर्वो भीमा समयज्ञो हविहरिः सर्वलक्षणलक्षण्यो लक्ष्मीवान् सम्मन्तिजयः विचरो रोहितो मार्गो हेतु दामोदरः सः महीधरो महाभागो वेगवान् अमितासनः उद्भवः क्षोभणो देवा श्रीगर्भः परमेश्वरः करणं कारणं कर्ता विकर्ता गहनो गुहा सायो व्यवस्थानः संस्थानः स्थान दोद्रुः पररिद्धः परमस्पष्टः तुष्टः पुष्टः शुभेच्छणः रामो विमायो विरजो मार्ग्यो नियो नयो अनया वीरः शक्तिमतां श्रेष्ठा धर्मो धर्मविदुत्तमः वैकुण्ठः पुरुषः प्राणः प्राणदः प्रणवः पृथुः हिरण्यगर्भः शत्रुन्धो व्याप्तो वायुर्धोज्झता ऋतुसुदर्शनः काला परमेष्ठी परिग्रह उग्र संवत्सरो दक्षो विश्रामो विश्वदक्षिणः विस्तारः स्थावरः स्थाणुः प्रमाणं बीजमव्ययम् अर्थो अनर्थो महाकेशो महाभोगो महाधन अनिर्विद्यः स्थविष्ठो अभूर्थमरम युपो महामख नक्षत्रनेमिः नक्षत्री क्षमः क्षामः सामहीनः यज्ञयुज्यो महेज्यस्य क्रतुः सत्रं सतां गतिः सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुक्तम् सुव्रतः सुमुखः सुक्षः सुघोषः सुखदः सुहृत् मनोहरो अर्जितं क्रोधो वीर्यबाहुर्विदारिणः ईश्वापना स्वयो यावदी नैकात्मा नैककर्मं कृते संवत्सरो संवत्सरो वत्सि रत्नगर्भो घनेश्वरः धर्म गुण धर्म कृत धर्मी सद सच्छरम यच्छरम अविज्ञात सहस्रांशु विधाता कृत लक्षणः गभस्तिनेमिः संवस्थः सिंहो भूत महेश्वरः
आदिदेवो महादेवो देवेशो देवभृद्गुरुः उत्तरो गोपित गोप्ता ज्ञानगम्यः पुरातनः शरीरभूत वृद्धोक्तः कपीन्द्रो भूरि दक्षिणः सोमपो अमृतपः सोम पुरजित पुरस्तमः विनयो जया सत्यसन्धो दासाहारः सात्वताम पतिः जीवो विनयिता साक्षी मुकुंदो अमित विक्रमः अम्भो निधिरन्तात्मा महोदधिशयो अतङ्कः अजो महर्षः स्वाभाव्यो जितामित्रः प्रमोदनः आनंदो नंदनो नंदः सत्यधर्माति विक्रमः महर्षि कपिलाचार्य कृतज्ञो मोदि निपतिः त्रिपदस्तिदाच्छाच्यो महावराहो गोविंदः सुषेणा कनकांदकी गुह्यो गंभीरो गहनो गुप्तचक्र गदाधरा वेदः स्वांगोजितः कृष्णो दृढसंसर्षणो अच्युतः वरुणो वारुणो वृक्षः पुष्कराक्षो महामनः भगवान् भगहानन्दी वनमाली हलायुधः आदित्यो ज्योतिरादित्यः सहस्रिणुः गतिसत्तमा सुन्धवः खण्डपुरुषारूढो द्रविणप्रदः विद एष प्रकसर्वदर्ग व्यासो वाचस्पतिः अयोनिजिः त्रिशामाशामगः वाशामा निर्वाणं भेषजं भिषक् संन्यासकृत क्षमा शान्तो निष्ठा शान्तिपरायणम् शुभांगः सातिन्दः स्त्रिष्टा मुकुदः कुवलेशयः गोहितो गोपति गोप्ता वृषभाक्षो वृषप्रियः अनिवर्ति निर्वृत्तात्मा संक्षेप्ता क्षेमकृत शिवः श्रीधः श्रियः श्रीनिवासा श्रीनिधि श्रीविभावनः श्रीधरा श्रीकरः श्रेया श्रीमान् लोकत्रयाश्रयः स्वच्छः स्वङ्गः सतानन्दो नन्दिज्योतिर्गणेश्वरः विजितात्मा विधेयात्मा सत्कीर्तिस्थित संशया उदीर्णः सर्वतः सुचरणीसः शाश्वती स्थिरः भूषयो भूषणो भूतिर्विशोको शोकनाशनः अर्चिष्मानर्चितः कुम्भो विशुद्धात्मा विशोधनः अनिरुद्धो अप्रतिरथा प्रदूनो मितविक्रमः कालनेमि विनः वीरा शौरिशूरजनेश्वरः त्रिलोकात्मा त्रिलोकेशः केशवा केशिहा हरिः कामदेवः कामपालः कामी कान्तः कृतागमः अनिर्देश विष्णुः वीरो अनन्तो धनञ्जयः ब्रह्माण्यो ब्रह्मकृत ब्रह्मवीर्वर्धनः ब्रह्मविद ब्रह्माणो ब्रह्मणी ब्रह्मज्ञो ब्रह्मप्रियः महाकर्मो महाकर्मा महातेजा महोरगः महाक्रतुमर्वाहिज्वा महायज्ञो महावहविः स्तव्यः स्तवप्रियः स्तोत्रम् स्तुति स्तोतारणप्रियः
पूर्णः पूरयेतः पुण्यः पुण्यकीर्तिरनमायः मनोजवस्तीर्थकरो वसुरेता वसुप्रदः वसुप्रदो वासुदेवो वसुसुमनः हवि स्तग्धि सद्गतिः संस्कृति सत्तः सद्भूतिः सत्यपरायणः शूरसेन यदुश्रेष्ठः सन्निवासः सुयामुनः भूतावासो वासुदेवः सर्वासु निलयो अनलः दर्पः दर्पदो द्रप्तो दुर्धरो अथा पराजितः विश्वमूर्ति महामूर्तिः दीप्तमूर्तिः अमूर्तिमान् अनेकमूर्तिरव्यक्तः शतमूर्तिः शतानन्दः शताननः एकौनैकः सवः कः किम यत यत पदनुत्तमम् लोकबन्धु लोकनाथो माधवो भक्तवत्सलः सुवर्णो वर्णो हेमाङ्गो वारङ्गः चन्दनाङ्गदी वीरः विषमः शून्यो घ्रताशीर्यचलशलः अगमानी मानदो मान्यो लोकस्वामी त्रिलोकधृत सुमेधा मेधजो धन्या सत्यमेधा धराधरः तेजो व्रसो श्रुतिधरः सर्वश्रद्रभरताम्बरः ग्रहो निग्रहो व्यग्रहो नैकशृङ्गो गदाग्रजः चतुर्मूर्तिः चतुर्बाहु चतुर्व्यूः चतुर्गतिः चतुरात्मा चतुर्भावः चतुर्वेद विदेकपात समावर्तो अनिवर्तात्मा दुर्जयो दुरतिक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिः शुभांगो लोकसारंगः सुतन्तुस्तव वर्धनः इंद्रकर्मा महाकर्मा कृतिकर्मा कृतांगमः उद्भवः सुन्दरः सुन्दो रत्ननाभः सुलोचन अर्को वाजसना श्रृंगी जयन्तः सर्वविजयी सुवर्णविन्दुरुच्छुभ्यः सर्ववागीश्वरेश्वरः महाहृदो महागर्तो महाभूतो महानिधः मुकुन्दः कुन्दराकुन्दः पर्जन्यः पावनो अनिलः अमृतांशो अमृतावपु सर्वज्ञ सर्वतोमुखः सुलभः सुव्रतः सिद्धा शत्रुजिच्छत्रुतापनः क्रोधो औटुम्बुरो अश्वत्थः चारुरान्ध्रनिषदूपनः सहस्राक्षी सप्तजिह्वा सप्तैद्धः सप्तवाहनः अमूर्तिरनधो अचिन्त्यो भयकृत भयनाशनः अणुबृहतः कृशः स्थूलो गुणवभ्रन्निगृणो महान् अर्धतः स्वधर्तः स्वायः प्राज्ञांसो वंशवर्धनः भारभृत कथितो योगी योगीश्वरः सर्वकामदः आश्रमः निर्मलः क्षामः सुपर्णो वायुवाहन धनुर्धनो धनुर्वेदो दण्डो दमयिता दमः अपराजितः सर्वशः नियन्तः नियमो यमः सत्त्वान् सात्विकः सत्य सत्यधर्मपरायणः
अभिप्रायः प्रियार्यो अर्हः प्रियकृत प्रीतिवर्धनः विहाय सगति ज्योति सुरुचिर्हूर्तभुगो विभः रविविरोचनः सूर्य सविता रविलोचनः अनन्तो हुतभुग्योक्तः सुखदो नैकजोग्रजः अनिविरणः सदा मर्षि लोकधिष्ठानं द्युतः सनाति सनातनतमः कपिला कपिर्व्यहयः स्वस्तिदः स्वस्ति कृते स्वस्तिः स्वस्ति भुक् स्वस्ति दक्षिणः अरौन्द्रः कुण्डली चक्री विक्रमजिते शासनः शब्दादिकः शब्दशः शिशिर सर्वरीकरः अक्रूरः पेशलो दक्षो दक्षिणः क्षमिणावरः विद्धत्तमो वीतभया पुण्यश्रवण कीर्तनः उत्तराणो दुष्कृतिः पुण्यो सुस्वाप्रशनाः वीरहारक्षणः सन्तो जीवनः पर्यवस्थितः अनन्तरूपो अनन्तश्रीः जितमन्युः भयापवः चतुरस्यो गम्भीरात्मा विदुषो व्यादिशो दिशः आनादिभूर्भवो लक्ष्मीः सुवीरो रुचिराङ्गदः जननो जन्म जन्मादिः भीमो भीम पराक्रमः आधारनिलयो धाता पुष्पहासः प्रजागरः ऊर्ध्वगः सत्त्वथचा ऊर्ध्वगः सत्पथाचारः प्राणिदः प्रणवः पडः प्रमाणं प्राणनिलयः प्राणभृत् प्राणजीवनः तत्त्वं तत्त्वविदेकात्मा जन्म मृत्युः जरातिगः भूर्भुवः स्वस्तारुस्तारः सविता प्रपीतमामः यज्ञो यज्ञपतिवर्यज्ञ यज्ञाज्ञो यज्ञवाहनः यज्ञभृत् यज्ञकृत यज्ञी यज्ञभुक् यज्ञसाधनः यज्ञान्तकृत यज्ञगुह्यमन्यमन्नादेव च आत्मयोनि स्वयं जातो वैखानः सामगायनः देवकी नन्दनः स्तुता चित्तिसः पापनाशनः शङ्खभ्रन्नन्दकी चक्री साङ्गधन्वा गदाधरः रथाङ्गपाणिरक्षोभ्यः सर्वप्रहरणायुधः सर्वप्रहरायुध ॐ नमः इति वनमाली गद्दी सांगृह शंखी चक्री चानंद की श्रीमान नारायणो विष्णुः वासुदेवो अभिरक्षतु। ओम नमो भगवते वासुदेवाय नमः। बोलिए श्री भगवान विष्णु की जय। तो दोस्तों, मित्रों, माताओं, बहनों, ये था श्री विष्णु सहस्त्र नाम का पाठ। आशा करता हूँ आपको पसंद जरूर आया होगा। आपसे निवेदन है, कृपया चैनल पर नए हैं तो सब्सक्राइब जरूर करें, वीडियो को लाइक करें, कमेंट बॉक्स में जय श्री हरि जरूर लिखें। इसी के साथ विदा लेते हैं, मिलते हैं किसी नई वीडियो, नई जानकारी, नए मंत्र के साथ। तब तक के लिए जय श्री कृष्ण।